अस्तु अन्यः मङ्गलाचरणं कुर्मः। यस्य ज्ञानदया सिन्धोरगाधस्य अनघः गुणाः सेव्यतामक्षयो धीराः सर्श्रिये चामृताय च। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः। अस्माकं क्रमे अमरकोशस्य प्रथमकाण्डस्य व्योमवर्गस्य प्रथमः पाठः गतपाठः प्रवृत्तः। तत्र षोडश नामानि यानि आकाशस्य वर्तन्ते तत्र कानिचन नामानि अस्माभिः पठितानि यथा द्यौ दिव् इत्येतद्द्वयम् अनयोः लिङ्गं स्त्रीलिङ्गं भवति। अभ्रं व्योम व्योम इत्यत्र व्योमन् इति नकारान्तः शब्दः पठितः। अत्र व्याख्यागताः केचन विचाराः कृताः। इदानीं द्वितीयः पाठः आरब्धः भवति। तत्र अवशिष्टानि यानि नामानि सन्ति तेषां नाम्नां विषये पठिष्यामः। अग्रिमं नाम अस्ति पुष्करम् इति। फलकं भवद्भिः दृश्यमानं स्यात् इति अहं चिन्तयामि। पुष्करम् इत्यत्र व्युत्पत्तिं कथयति। क्षणमेकम्। पुष्यति पुषपुष्टौ दैवादिकः गणः। पुष कित् अनेन करच् प्रत्ययः कित्वञ्च। हम्म, नाम करच् प्रत्यये किदतिदेशः क्रियते। कित्वस्य अतिदेशः क्रियते नाम एषः स्वभावतः कित् नास्ति। एषः केवलः चित् एव अस्ति। ककारः अत्र इति संज्ञकः नास्ति। एवं खलु। कित् अतिदेशः क्रियते। किदतिदेशः कुतः। पुगन्तलघुपदस्य चैतन्येन पुषधातोः लघुपदगुणः यथा न स्यात् तदर्थम्। अतः पुष्कारा चकारस्य इति संज्ञा भवति। चित्करणस्य तु स्वरे विशेषः भवति। पुष्कारा पुष्करशब्दः सिद्धः भवति। पुष्कं वारि राति। पुष्कम् अर्थात् वारि जलस्य पर्यायशब्दः तद् राति। रादाने किमपि अस्ति ददाति इति स्वामी अपि कथयति इति। पुष्करं गगनपद्मवारिषु इत्यपि क्वचित् कुतश्चित् अथवा कस्यचित् ग्रन्थस्य वचनम् अत्र लिखितमस्ति। कः ग्रन्थः इति तु द्रष्टव्यम्। गगनार्थे पद्मार्थे वार्यर्थे पुष्करशब्दः अपि भवति। पुष्करं हैमकोशस्य उदाहरणं ददाति। पुष्करं द्वीप पुष्करं द्वीप तीर्थ अहिः अर्थात् सर्पः खगः राग औषधान्तरे। हम्म, तूर्यास्ये असि फले। हम्म, काण्डे शुण्डाग्रे। एतावत्सु एतावन्ति अन्यानि अपि अथवा एतावन्तः अन्येपि पर्यायार्थाः अन्येपि अर्थाः सन्ति। येषु अर्थेषु पुष्करशब्दः प्रयुज्यते। तदर्थं हैमकोशस्य इदमुदाहरणं प्रदत्तं वर्तते। श्लोकः प्रदत्तः वर्तते। अत्र बहवः शब्दाः मध्ये सन्ति। तूर्यास्यम् असिफलम् इत्यादिकं। तदर्थं कोशान्तराणि द्रष्टव्यानि अथवा हैमकोशस्य क्रमशः अध्ययनं करणीयम्। अग्रे अस्ति अम्बरम् अविशब्दे इति धातुः। भावे घञ् प्रत्ययः भवति। इदित् अस्ति एषः धातुः इदित्वान्नं भवति। अतः अम्बवा इति जायते। बवयोरभेदः इति शाकटायनादिषु उच्यते। तदा वकारस्य बकारस्य अम्बः। हम्म। तर्हि प्रकृते श्लोके तत्र किमस्ति। पुष्करम् अम्बरम् अम्बः अम्ब शब्दः सिद्धः खलु। घञन्तः अम्बशब्दः जलार्थे।
तं राति नाम ददाति यत् तत् आकाशं रादाने इति धातुः प्रसिद्धः अम्बरम् इति सिद्ध्यति हम्म। अम्बरं मेदिनीकोशस्य पङ्क्तिं ददाति अम्बरं न द्वयोर्व्योम्नि सुगन्ध्यन्तरवस्त्रयोः इति मेदिनीकोशे उक्तमस्ति अम्बरं न द्वयोः हा, स्त्रीलिङ्गे पुल्लिङ्गे च एतत् नास्ति नपुंसकलिङ्गे अस्ति इति अभिप्रायः स्यात् व्योम्नः अर्थे सुगन्ध्यन्तरवस्त्र सुगन्ध्यर्थे अन्तर्वस्त्रार्थे चापि अम्बरशब्दः प्रयुज्यते इति मेदिनीकोशस्य उदाहरणमिदमस्ति महोदय, तत्र राति इत्युक्ते तदा ददाति, आम्, ददाति वा? रादानार्थकः धातुः अस्तु अस्तु। अदा अम्बः इत्युक्ते तत्र जलम् इति उक्तं किल? आम् आम् अस्तु। तथा ततः नभः इति अस्ति अग्रे नभोऽन्तरिक्षं गगनमनन्तं सुरवर्तमखम् इति न ह्यते मेघैः णः बन्धने मेघैः यस्य बन्धनं क्रियते तद् अस्माकं तथा भासते यद्यपि तथा न सम्भवति आकाशस्य बन्धनं कर्तुं न किमपि न यः कोऽपि स्थूलपदार्थः तत्र क्षमः अस्माभिः तथा अनुभूयते नाम ओः आकाशं बद्धम् अस्ति इति णोपदेशः धातुः एषः नो नो नः इत्यनेन णकारस्य नकारः भवति नः इति अवशिष्यते नहेर्दिविभश्च इत्यसुन् नः धातोः सुन् प्रत्ययः भवति नः अस् पुनः हकारस्य भकारादेशोऽपि भवति पश्चान्तादेशः नभ अस् नभस् नभः नभसि नभांसि एवं तत्र नपुंसकलिङ्गे रूपाणि भवन्ति न बभस्तीति वा क्विप् न बभस्ति इति क्विपि सति अपि साधितम् अस्ति हम्म, न बभस्ति बभस्ति इत्यत्र कः धातुः एषः बभस्ति बभ वा अथवा जौ किमपि जौहोत्यादिकस्तु नास्ति पश्यामः बभस्ति हा, भस् एव अस्ति हा सत्यं जौहोत्यादिक एव अस्ति तद् द्वित्वादिकार्यमस्ति खलु अभ्यासकार्यं तर्हि भस भर्त्सन दीप्त्योः एवमपि व्युत्पत्तिः उक्ता अस्ति पश्यन्तु न बभस्तीति वा क्विप् तर्हि नै उपपदे भस् धातोः क्विप् भवति क्विपः सर्वलोपः नभस् हम्म, नभः नभसि नभंसि एवमपि सिद्ध्यति पुनः नभते णभ हिंसार्थकः अपि धातुः अस्ति असुन् प्रत्ययः औणादिकः नभस् नाम शान्तमस्ति इदम् सकारान्त अग्रे तत्र मेदिनीकोशस्य श्लोकमेकं ददाति नभः क्लीबं व्योम्नि नपुंसकलिङ्गे आकाशार्थे भवति पुमान् घने मेघार्थे पुल्लिङ्गे भवति घ्राणश्रावणवर्षासु बिसतन्तौ पतद्ग्रहे घ्राणार्थे श्रावणार्थे वर्षार्थे बिस बिसस्य तन्तोः अर्थे बिसः कः भवति द्रष्टुं पतद्ग्रहे ग्रहः कश्चन पतन् अस्ति तादृशे अर्थे अपि नवशब्दः प्रयुज्यते किम् मेदिनीकोशे अस्ति इति कथयति ततः विश्वकोशस्यापि एकं श्लोकं ददाति नभो व्योम्नि नाम व्योम्नः अर्थे भवति नभा मेघे नभाः नभसौ नभसः एवं पुल्लिङ्गे मेघार्थे भवति श्रावणार्थे भवति पतद्ग्रहे अर्थे भवति ग्रहणे भवति मृणालसूत्रार्थे भवति वर्षासु वर्षाशब्दः नित्यबहुवचनान्तः वर्षार्थे भवति च नभाः स्मृतः स्मृतः इति विश्वः विश्वकोशे
एवमपि अस्य अन्येपि अर्थाः उक्ताः सन्ति। हम्म, हा, ततः अन्तरीक्षम् इत्यपि अस्ति, परन्तु अग्रे किं कथयन् अस्ति पश्यामि, पश्यामः। हा, तद् अन्तरीक्षविषये अग्रिमं नाम अन्तरीक्ष इति अस्ति खलु, अथवा तद्विषये कथयति वा पश्यामः किम् अस्ति। न न न, अत्यविचमितमि इति उणादिसूत्रमस्ति इति इत्यसच् प्रत्यये तु नभसम् अदन्तमपि ओहो। असच् प्रत्ययः तर्हि नभ असा नभसा नभसः पुंसि इत्युणादिवृत्तौ उणादिवृत्तौ एवं तर्हि तु नभसः नभसौ नभसाः एवमपि अकारान्तोऽपि एषः शब्दः अस्ति इति भावः। हम्म। हैमकोशे तत्र अकारान्ततयापि प्रयोगः प्रदर्श्यते। नभसस्तु नदीपतौ गगने नदीपतिः कः समुद्रः गगनम् आकाशं प्रावृषि प्रावृट्का वृष्टिः नाम एतेषु शब्देषु एषः अकारान्तशब्दः तत्र हैमकोशे अपि उक्तः अस्ति इति भावः। न एतद् नभसविषये एव चर्चा आसीत्, अन्तरीक्षशब्दविषये अग्रे इदानीम् उच्यते। किमुच्यते? द्यावा पृथिव्योः अन्तः ईक्ष्यते नाम तत्र द्युलोकः यः अस्ति पृथ्वीलोकश्च यः अस्ति तयोः अन्तः मध्ये ईक्षते नाम दृश्यते ईक्षदर्शने। तर्हि अन्तर् इति रेफान्ते उपपदे ईक्षदर्शने इति धातोः कर्मणि घञ् प्रत्ययः भवति। ईक्षते कः ईक्ष्यते? एतद् गगनम् ईक्षते, गगनमत्र कर्म ईक्षक्रियायाम् अथ कर्मणि घञ्। अग्रे किं कथयति? तर्हि अन्तर् ईक्ष आ अन्तरीक्ष विभक्तिकारे कृते अन्तरीक्षम् इति सिद्ध्यति। अग्रे कथयति वेदे तु छान्दसं ह्रस्वत्वम्। वेदे ईकारस्य ह्रस्वः इकारः अपि दृश्यते। अन्तरिक्षम् अन्तरीक्षमिति अन्तरिक्षमिति वेदे दृश्यते। अग्रे कथयति अन्तरिक्षाणि रिक्षाणि नाम नक्षत्राणि अस्य रिक्षाण्यस्य ऋक्षाणि अर्थात् नक्षत्राणि अस्य वर्तन्ते कस्य यस्य नभसः तन्नभः अथवा तद् अन्तरिक्षम् आकाशम् बृहदरादित्वात् इति इत्थम् कुत्र इत्थम् अन्तर ऋक्षाणि एकक्षणम् अन्तर ऋक्षाणि अस्य इत्थं कस्य स्थाने कृतम् ऋकार न ऋकारस्य स्थाने इत्थं कृतं वा पुरुषोदरादित्वात् इत्येव अवगन्तव्यम्। अतः एव अन्तर् इक्षम् अन्तरिक्षम् इति ह्रस्वः इकारः लभ्येत। ऋक्षा शब्दस्य ऋकारस्य प्रीतयुद्धातो भवति वा? नैव नैव ऋति धातुः न पृषोदरादीनि यथोपदिष्टम् एकं सूत्रमस्ति। तत् सूत्रं किमपि कर्तुं शक्नोति शिष्टप्रयोगं दृष्ट्वा। तर्हि अत्र अन्तर्ऋक्षाणि अस्य इति स्थिते बहुव्रीहि अन्तर्ऋक्षा ऋक्ष इत्यनयोः शब्दयोः यदा क्रियते तदा अस्य ऋवर्णस्य स्थाने इकारः प्रचोदरादित्वात् भवति। अन्तर् इक्ष अन्तरिक्ष इति सिद्ध्यति। प्रचोदरादीनि यथोपदिष्टं तत् शिष्टानां प्रयोगाणां यदि सूत्रैः पाणिनीयसूत्रैः व्युत्पत्तिः न सम्भवति तर्हि तान् प्रयोगान् प्रचोदरादिगणे स्थापयन्तु। कथञ्चित् वा तेषां व्यवस्थां कुर्वन्तु, क्लेशः नास्ति। ज्येष्ठैः कृताः प्रयोगाः सर्वेपि मया अङ्गीक्रियन्ते इति सूत्रकारस्य तस्य गणस्य रचनायाः अभिप्रायः भवति।
एवं खलु। अग्रे किं गतम् अस्मिन् पक्षे अन्तरिक्षमिति ह्रस्वमध्याः नाम एवं व्युत्पत्तिः यदा क्रियते तदा अन्तरिक्षमिति इत्थं कृत्वा मध्ये तत्र ह्रस्व इकारः श्रूयते। अधिकरणव्युत्पत्तिस्तु नोचिता ल्युटाघयोबाधप्रसङ्गात् अधिकरणव्युत्पत्तिः केनापि उक्ता अस्ति यदि कर्मणि घञ् न न न प्रकारान्तरेण नाम अस्मिन् जायते किमपि तादृशम् अन्तरिक्षाः अन्तर्वृक्षाणि यस्य अधिकरणार्थः अत्र न भवति तदा ल्युटा घयो बाधः तदा ल्युटा घयः बाधः भवति तस्य अपवादः भवति इति कर्मणि घञ् इत्यत्र यद्यपि अधिकरणव्युत्पत्तिः न कृता अत एव अधिकरणव्युत्पत्तिः न कृता अपि तु कर्मणि घञ् इति उक्तम् इति अस्ति। महोदय वृक्षा इत्युक्ते किमस्ति? वृक्षं वृक्षे वृक्षाणि नक्षत्रम् ओ, अस्तु। अत्र अन्तर्शब्दः कीदृशः अव्ययम् अर्थः? अस्तु अस्तु। अन्तः इत्यर्थे अंदर इस ओ, अर्थ। अन्तः इति अर्थे। हिंदी का अंदर अंतर से ही आया है इनसाइड। अच्छा जी। अग्रे अस्ति अन्तरिक्षशब्दानन्तरं गगनम् इति अस्ति पश्यामः किमुच्यते। न न हा गच्छन्ति अनेन अस्मिन् वा आकाशमस्ति चेदेव गमनं सम्भवति खलु आकाशं नास्ति चेत् गमनं किमपि न शक्यते। गमेर्गश्च गम धातोः गप् प्रत्ययः भवति न तथा न गम धातोः युच् प्रत्ययः भवति मकारस्य धातोः मकारस्य गश्चान्तादेशः भवति तर्हि गम ग मकारस्य नकारः गन् ग गङ् हा? गश्चान्तादेशः इति युच् युचः अनादेशः खलु आन हा हा सम्यक् अस्ति खलु गम यु गम गम अन मकारस्य गकारः गग अन गगन एवं सिद्ध्यति एवं खलु। तर्हि अग्रे अस्ति कः शब्दः अनन्तम् नास्ति अन्तः यस्य तत्र तु बहुव्रीहि तावदेव मेदिनीकोशस्य श्लोकान् कथयति अत्र अनन्तः केशवे शेषे नाम अनन्तशब्दस्य एते पर्याय अर्थाः अन्ये अर्थाः अपि सन्ति केशवः शेषः पुमान् अनवधौ त्रिषु अनवध्यर्थे त्रिषु त्रिलिङ्गः एषः शब्दः नाम केशार्थे शेषार्थे तु पुमान् भवति पुल्लिङ्गे भवति अनवधौ यत्र अवध्यर्थः न भवति अवधिः नाम काचित् सीमा कालः अतः तत्र तु अवधिभिन्नार्थे तु त्रिलिङ्गे त्रिलिङ्गः अपि एषः शब्दः अनन्ता च विशल्यायां शारिवादूर्वयो शारि शारिवादूर्वयोरपि शारिवा किमस्ति शारिवा इति पृथक् शब्दः स्यात् वा द्रष्टव्यम् दूर्वयोर् शारिवा दूर्वा अपि च विशल्या अस्मिन् अर्थे स्त्रीलिङ्गे अस्ति कणादुरालभा पथ्या पार्वत्यामलकीषु च पार्वती आमलकी पथ्या इत्यादिषु च स्त्रीलिङ्गे अस्ति विश्वम्भरा गुडूच्योः विश्वम्भर प्रायः इमः औषधयः सन्ति इति चिन्तयामि विश्वम्भर गुडूचि इति आयुर्वेदे प्रसिद्धा औषधिः अस्ति एका अमृतवल्लरी इत्यपि उच्यते अपि च हिन्द्यां गिलोय इति वदन्ति गुडूचि स्यात् अनन्तं सुरवर्त्मनि सुरवर्त्मार्थे नपुंसकलिङ्गे पुनः एतत् भवति इति पर्यायशब्दाः अपि अत्र उक्ताः सन्ति मेदिनीकोशस्य उदाहरणम् अग्रिमशब्दः अस्ति सुरवर्त्मा इति तत्र किं कथयति एकक्ष-
सुराणां वर्त्म, वर्त्म नाम गृहं, स्थानं। तर्हि षष्ठी समासः अस्ति। वर्त्मन् शब्दः भवति तत्र नकारान्तः तावत्। ततः खम् इति अस्ति अत्र। खनु अवधारणे इति धातोः डप् प्रत्ययः वार्तिकेन अन्येभ्यः उपदिश्यते इति किमपि स्यात् द्रष्टव्यम्। अत्र सूत्रसङ्ख्यां प्रति गत्वा खनु अवधारण खण्ड डकारस्य अकारः अवशिष्यते डित्तसामर्थ्यात् अन् इति टेः लोपः भवति ख अख खम्। इति पश्यन्तु अग्रे हैमकोशस्य पङ्क्तिं कथयति। खं स्वः संविदि व्योमनि इन्द्रिये शून्ये बिन्दौ मुखे खस्तु सूर्ये इति हैमः। एवं बहवः अर्थाः सन्ति अस्य। सप्तमी अस्ति सर्वत्र संविदि संवित् इत्यर्थः। व्योम्नि इन्द्रिये शून्ये बिन्दौ मुखे खस्तु सूर्ये सूर्यार्थे पुल्लिङ्गे भवति। खर्वत्यस्मिन् वा तर्हि खर्वगतौ खर्बगतौ इति धातुः अस्ति डप् प्रत्ययः भवति खर्ब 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 इत्यत्र डप् प्रत्यये सति अ, तिलोपः भवति खलु। तिलोपः खर्ब बकारान्तः चेत् धातुः तर्हि खर्ब इत्यत्र टिः कः केवलः बकारः एव खलु। तथा चेत् रेफः तु अवशिष्येत खलु। तथा चेत् खर इति जायेत खम् इति न जायेत खलु। अतः कथं खर्बगतौ इति उक्तम् एतद् द्रष्टव्यमस्ति। यतः पकारान्तः एव एषः धातुः स्वीकरणीयः खर्बति खर्बतः खर्बन्ति इति किमपि स्यात्। तथा चेत् खर् इत्यत्र बकारः टिभूतः यः अस्ति तस्य लोपात् परं रेफस्य लोपव्यवस्था अपि वक्तव्या खलु। रेफः कुत्र गतः इति अत्र शङ्का जायते। अस्तु पश्चात् समाधानं किमपि भवति चेत् भवन्तः अपि सूचयन्तु। एवमस्ति विषयः। समाधानं लघु एव स्यात् परन्तु सद्यः न स्मरन् अस्मि। यदि किमपि समाधानं न लभ्यते तर्हि ऋणादीनां बहुलं प्रवृत्त्या रेफलोपः अपि वक्तव्यः तावदेव। क्षन्तव्यम् ऋणादीनां न कृतां कृतः अपि सर्वे प्रत्ययाः बहुलं प्रवर्तन्ते इति अस्ति सिद्धान्तः। ततः अग्रिमं नाम किम् अस्ति वियत्। वियतनाम की ओर ले चलते हैं अब आपको। वि विश्वतः इति व्याप्नोति नाम सर्वतः व्याप्नोति। तर्हि वि उपसर्गपूर्वकात् इण धातुः तस्मात् शत्रुप्रत्ययस्य अत् इति अवशिष्यते। वि इ अत् एवं खलु। तर्हि प्रकृते वियत् यत्र हम्म, कथं व्युत्पत्तिः नाम विपठितः इण आगतः वि इत्यस्य विश्वतः नाम सर्वतः इति अर्थः स्वीकृतः व्याप्नोति। तर्हि तदर्थे व्याप्त्यर्थे इण धातु स्वीकृतः चेत् तर्हि वि इ अत् तर्हि ह्रस्व इकार शब्द ह्रस्व इणो यण् किमपि अस्ति वा किं कथयति पश्यामः। तथा तदा एव सम्भवेत् यथा सवर्णदीर्घापत्तिः।
निमित्तानि कानि तस्य? इणोऽङ्गस्य इणादेशः भवत्यचि परतः सम्यगेव अस्ति खलु तर्हि। यन्ति इति बहुवचने भवति तर्हि अच् अस्माकं सद्य लब्धः एव। तर्हि इकारस्य स्थाने यकारः आगतः यणभूतः। अच् परतः अस्ति एव शत्रुप्रत्ययस्य। एवं खलु। अतः वि य अत् वियत् एवं सिद्ध्यति। सम्यक्। अग्रे किमस्ति? वियच्छति न विरमति इति वा। विपूर्वकात् यमेः नाम विपूर्वकात् यम् धातुः अस्ति। अन्येभ्यो दृश्यते इति क्विप् कौतगमादीनामिति मलोपे। तर्हि वि य तुक् ह्रस्वस्य प्रतिकृति तुक् वियत् नाम यम् धातुः मकारस्य लोपः जातः इति तावत् तुकि वियत् इति शब्दः सिद्धः भवति। हम्म। अग्रिमं नाम किमस्ति? वियत् वियत् विष्णुपदम्। विष्णोः पदम् आस्पदं स्वरूपं वा विष्णोः पदं क्रमः अत्र इति स्वामी तन्न अस्तु एषः खण्डनविषयः। विष्णोः पदं विष्णुपदं तावत्। यथा एकं शिरः बलेः उपरि एकः पादः बलेः शिरसि न न पूर्वं क्रमः कथमासीत् वामनावतारस्य? एकः पादः पृथिव्याम् एकः पादः आकाशे तर्हि तृतीयः पादः कुत्र स्थापनीयः? मम शिरसि एव स्थापय इति अपि कथा अस्ति खलु पुराणे। अतः विष्णोः पदमपि भवति एतत्। परन्तु अन्येपि अर्थाः सन्ति। पदशब्दाः शब्दस्य चरणार्थः एव न आस्पदं स्वरूपं वा पश्यन्तु। अत्र वेदसिद्धान्तः अस्ति। विष्णोः रूपं भवति एतत्। किम् आकाशम् अतएव वेदः कथयति ॐ खं ब्रह्म। ब्रह्म नाम ईश्वरः कीदृशः इति आदौ यदि अवगन्तव्यं तर्हि यथा आकाशम् अस्ति तथा अस्ति तद् ब्रह्म। आद्यन्तरहितः आकाररहितः परन्तु सर्वेषु आकारेषु विद्यमानः। यथा आकाशः तद्वत् सः ईश्वरः। आकाशं द्रष्टुं न शक्नुमः श्रोतुं न शक्नुमः परन्तु अनुभवं कर्तुं शक्नुमः तस्य। एवमेव ईश्वरस्यापि अनुभवः एव भवति तावदेव इति अस्ति विषयः। विष्णुपदम् एतदर्थमस्ति। अग्रखण्डनमस्ति स्वनमिना यदुक्तं तन्नास्ति अधिकरणबहुव्रीहि प्रसङ्गात् इति अस्ति। अग्रे किं कथयति? अग्रे श्लोकः अस्ति हैमकोशस्य प्रायः। विष्णुपदं नभोऽब्जयोः नभसः अर्थे अब्जार्थे विष्णुपदं भवति। विष्णुपदस्तु क्षीरोदे विष्णुपदी सुरापगा। एवं भिन्नभिन्नलिङ्गे अर्थान्तराणि सन्ति। सङ्क्रान्तिर्द्वारिका चापि अस्ति हैमकोशस्य श्लोकः एषः। अग्रे कः शब्दः? आकाशम् आसमन्तात् काशन्ते सूर्यादयः अत्र। आ उपसर्गपूर्वकात् काशधातोः हलश्च इत्यनेन घञ् आकाशम् आकाशः उभयथा विभक्ति इत्युक्तं खलु। विष्णुपदं वा तु पुंस्य आकाश विहायसि। तर्हि विहायस शब्दः विशेषेण हाययति अर्थात् गमयति विमानादीन्। तर्हि उपसर्गपूर्वकात् हयगतौ इति णिजन्तात् धातुः असुन्। उपधः वृद्धिः विहाय णिच् अस् णेर्लोपः विहायस् विहाय अस् विहायस्। एवं खलु। पुंसि आकाश विहायसि। विष्णुपदं वा तु पुंसि विष्णुपदं विष्णुपदः इति तत् न न न न। हाँ एतदेव वा तु पुंसि इति आकाश विहायसि इत्यनेन इत्यनेन सम्बध्यते। नाम आकाशम् आकाश विहायः विहायाः पुल्लिङ्गे विहायाः विहायसौ विहायसः नपुंसकलिङ्गे विहायः विहायसि विहायांसि यथा नभशब्दः नभस्शब्दविषये कथितमासीत् परन्तु नभसशब्दः पुल्लिङ्गे अर्थान्तरे अस्ति। एतत्तु पुल्लिङ्गे नपुंसकलिङ्गे उभयथापि तत्र आकाशार्थे भवति विहायसशब्दः इति भावः। विशेषेण हायति गमयति विमानादीन् इति उक्तमेव। विजहाति भुवं वा इत्यपि अस्ति। विउपसर्गपूर्वक हा ओहाक् त्यागयति धातुः। वही हा धायभ्यश्छन्दसि इति असुन् विहा
णिप् इत्यस्य अनुवृत्तेर्युगागमः अपि भवति नाम एवमपि विहायशब्दः भवति विपूर्वात् जहाते बहुलकादनुसन्निति मुकुटः तन्न असनो धातुमात्रत्वात् विहितत्वेन अस्य एतत् खण्डनमस्ति एकार्षवणप्रसङ्गात् इत्यस्ति पुंस्य आकाशविहायसि वातु पुंसितु इति तेन आकाशः विहायाश्च तदेव पुल्लिङ्गे अपि भवति वातु पुंसीति तुशब्दात् उत्तरान्वयी तत्र श्लोके वातु तुशब्द तुशब्देन पुंसि इत्यस्य अन्वयः आकाशविहायोभ्यां सह अस्ति न तु विष्णुपदम् इत्यनेन सह अस्ति तदेव यदहं वदन् आसम् विदुर्विहायसं व्योमपक्षिणश्च विहायसः इति शाश्वतः शाश्वतकोशे अपि एवम् उदाहरणं प्रदत्तानि तथा विहायाः पश्यन्तु प्रथमविभक्तेः एकवचनमस्ति विहायाः विहायसौ विहायसः शकुनौ पुंसि गगने पुन्नपुंसकम् एवं तत्र मेदिनीकोशे उक्तमस्ति षोडश आकाशस्य इमानि नामानि भवन्ति इति व्योमवर्गः च अत्र सम्पन्नः सम्यक् मान्यः विहाय इति पक्षी नास्ति वा महोदय? अस्ति तद् अपि अस्ति शकुनौ विहायाः शकुनौ शकुनिः नाम पक्षी ओ आकाशाः अपि अस्ति तृतीयश्लोकः अपि अस्ति महोदय अष्टाध्याय्यां, परन्तु अत्र तु व्योमवर्गविरामम् न इति। सः प्रक्षिप्तश्लोकः ओ अस्तु अस्तु। प्रक्षिप्त मूलपाठः एषः एव अग्रे अस्ति एवं किं विहाय सोऽपि न कोऽपि द्युरपि स्यात् तदव्ययम् तारावतमन्तरिक्षं च मेघाध्वा च महाबिलं विहाय शकुने पुंसि गगने पुंस एते अन्येपि प्रक्षिप्तश्लोकाः सन्ति महोदय प्रक्षिप्तश्लोकाः इत्युक्ते केन रचितं तर्हि तत्र? कैश्चित् रचितं तावत् इदानीं अत्र पश्यन्तु एकः अन्य कोशान्तरीयाः अपि सन्ति यथा विहायाः शकुने पुंसि गगने पुंसकम् इति पश्यन्ति स्यात् भवति तत्र तत् पश्यतु एषः श्लोकः मेदिनीकोशस्य अस्ति सः अपि तत्र दत्तः अतः प्रक्षिप्ताः केचन सन्ति केचन कोशान्तरीयाः अपि सन्ति एवमपि अस्ति तेषां विवरणं व्याख्याता क्वचित् करोति क्वचित् न करोति तावत् यथा अत्र कृतवान् अस्ति व्याख्यायां कृतवान् अस्ति मूले न कृतवान् अस्ति मूले तु एते एव इति भावः महोदय प्रक्षिप्तशब्दः तत्र क्षिप् धातुतः भवति वा क्षेपणे इति आम् धातु? आम् आम् प्रौसरपूर्वकात् तद् मिक्सिङ्ग् इत्यर्थे भवति मिलावट् मिलावट् इति अर्थे क्षिप्त इत्युक्ते तत् थ्रो इति अर्थे अपि अस्ति किल? तत्तु फेङ्क्न इत्यर्थः फेङ्कनार्थे नास्ति किल तत्र तु? यहाँ पर फेंकना अर्थ में नहीं अत्र तो अस्तु मिलाया गया है मिलावट अस्तु अस्तु। परंतु एते प्रक्षिप्तश्लोकाः अपि अर्थयुक्ताः एव सन्ति कोशान्तरीयाः भवन्तः कुत्रचित् उद्धरणानि लभ्यन्ते कुत्रचित् नापि लभ्यन्ते इति अस्ति महोदय क्षम्यतां महोदय नभते अत्र नभ हिंसायाम् असुन् प्रत्ययं कृत्वा महोदय अत्र को अर्थः कस्य नभते कस्य कः नभते अर्थः? नभते नभ नभ धातुः सुन् प्रत्ययः तावदेव नभ अस् नभस् जातम् हिंसायाम् इति अर्थे कथं सम्बन्धः सर्वत्र धातूनाम् अर्थाः यथावत् गृह्यन्ते इति नास्ति अर्थान्तराणि अपि स्वीकरणीयानि भवन्ति धातूनाम् अनेकार्थत्वमिति प्रसिद्धमस्ति अत्र को अर्थः स्वीकरणीयः द्रष्टव्यं हिंसाप्रसङ्गः कश्चन पुराणादिषु अस्ति इति तद् द्रष्टव्यम् अथवा यथा किमपि पूर्वमपि एकः धातुः आगतः खलु बभस्ति इत्यत्र तत्र बभधातुः प्रायः दीप्त्यर्थः अपि दृष्टः वा इति अतः व्याप्नोति इत्यर्थम् अपि स्वीकर्तुं शक्नुमः आकाशस्य प्रसिद्धानि यानि लक्षणानि सन्ति तानि लक्षणानि आदाय अन्यार्थम् अन्यम् अन्यत् प्रसिद्धार्थं कमपि स्वीकर्तुं शक्नुमः
सम्यक्। अस्तु। अन्यप्रश्नः महोदय, स्युः कृपया हा। महोदय एकः महोदय, गगनं गच्छति अनेन न अस्मिन् वा? अत्र को अर्थः महोदय, अनेन न अस्मिन् वा? कुत्र कुत्र भवान् दर्शयतु। गगनं गगनं। अत्र दर्शयतु, झटिति दर्शयतु, मम समयः जातः। ततः यदि अधिकं स्यात् तर्हि समूहे वदिष्यामि, अन्यथा अत्र दर्शयतु महोदय कुत्र अस्ति। इतोपि अधः गच्छामि। अन्तरिक्ष इति शब्दानन्तरं गगनमागतं खलु। आं महोदय, अत्र पश्यतु, तत्रैव गच्छति अनेन न अस्मिन् वा? फलके दृश्यते भवता। हाँ, गच्छन्ति अनेन अस्मिन् वा, जिससे जाते हैं अथवा जिसमें जाते हैं वो गगन है इत्यर्थे। अत्र गच्छन्ति अनेन करणार्थः सिद्ध्यति, गच्छन्ति अस्मिन् इति अधिकरणार्थः सिद्ध्यति। युच् प्रत्ययस्य अर्थद्वयं सिद्ध्यति इति भावः। सम्यक्। रजनीश जी। महोदय, एकः अन्य जिज्ञासा अस्ति। महोदय तत् कृपया भवान् समूहे स्थापयतु, अहं विलम्बितः। अस्तु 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 महोदय, यस्य धन्यवादः। ज्ञानदया सिन्धोरगाधस्य अनघः गुणाः सेव्यतामक्षयो धीराः सर्षिये चामृताय च। समूहे वा अग्रिमे पाठे वा कथञ्चिदपि शक्यते। नमो नमः। एवञ्च तत्र अस्य व्योमवर्गस्य अन्तिमः द्वितीयः च पाठः सम्पन्नः। अग्रिमे पाठे अग्रिमविषयान् आदाय उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। क्षन्तव्यम्।